नमस्काराः सुधीयः सिद्धान्तकौमुद्याः पिङन् प्रकरणान्तर्गत अदादिप्रकरणपाठे भवतां स्वागतम् अस्ति। अद्य त्रयोविंशत्यधिक-द्विशततमः पाठः प्रारभ्यते। विगते पाठे हनहिंसागत्योः इति धातोः लट्लकारम् आरभ्य लृट्लकारपर्यन्तं रूपाणि यथास्थानं साधयित्वा प्रदर्शितानि निगदितानि। ततः अग्रे लोट् लकारम् आरभ्य अवशिष्टानाम् अन्येषां लकाराणां रूपाणि यथास्थानं साधयित्वा प्रोच्यन्ते। तत्र लोटि लकारे यथा जानन्ति अन्येषु धातुषु अपि लट् लकारवत् रूपाणि साधयित्वा लोट् प्रयुक्तानि विशेषकार्याणि भवन्ति। यथा प्रथम पुरुषैकवचने लटि रूपं भवति हन्ति, तद्वत् लोटि लकारे हन्ति इति रूपं साधयित्वा लोटः विशेषकार्यम् अस्ति एरुः, तेन तेः इकारस्य उकारादेशो भवति, तेन रूपं भवति हन्तु। आशिषि अर्थे लोटि लकारे तुह्योस्तातङ्गाशिष्यन्यतरस्याम् इति सूत्रेण तोः स्थाने तातङ्गादेशो भवति। तातङ्गी अनुबन्धलोपे तात इति रूपम् अवशिष्यते। तर्हि किं रूपं जायते? हन् तात। तातङ्गः ङित्वात् झलादित्वाच्च तस्मिन् परे धातोः नकारस्य लोपो भवति। अनुदात्तोपदेश वनति तनोत्यादीनाम् अनुनासिकलोपो झलि किङिति इति सूत्रेण। यथा लटि तसि थसि परे तथैव अत्रापि तातङि परे नकारलोपः। नकारलोपे कृते धातौ ह इति अवशिष्टं प्रत्ययः अस्ति, तात रूपं सिद्धं हतात्। एवं च हन्तु हतात् इति रूपद्वयं जातं। द्विवचने लट्वत् नकारलोपं कृत्वा हतस् इति रूपं साधयित्वा तसः स्थाने तस्थस्थमिपां तान्तं तामः इति तामादेशो भवति। अतः रूपं भवति हताम्। बहुवचने लट्वत् घ्नन्ति इति रूपं साधयित्वा एरुः इति इकारस्य उकारे घ्नन्तु इति रूपं भवति। मध्यम पुरुषैकवचने लट्वत् हन् सि इति रूपं साधयित्वा सेर्हि अपि च इति लोटः कार्यम् अस्ति। लोटि मध्यम पुरुषैकवचने सेः स्थाने हि आदेशो भवति। सेर स्थाने हौ आदेशे रूपं जातं हन् हि। अत्र हौ परे हन धातोः ज इति आदेशो विधीयते। सूत्रमस्ति हन्तेर्जः। पदद्वयमस्ति, हन्तेः इति षष्ठ्यैकवचनान्तम् एकं, जः इति प्रथमैकवचनान्तम्। हन्तेः धातोः स्थाने, हन धातोः स्थाने जः आदेशो भवति। कुत्र भवति? हौ परे। हौ इति पदम् अनुवृत्तं शा हौ इति सूत्रात्। हौ अर्थात लोटि लकारे मध्यम पुरुषैकवचने सेः स्थाने यः हि आदेशः तस्मिन् हौ आदेशे परतः हन धातोः स्थाने जः अकारान्तः आदेशो भवति। जादेशे कृते
रूपं जातं ज हि। ज इति अकारान्तम् अस्ति, तस्मात् परः हि अस्ति, तर्हि किं भवति? अकारात् परस्य हेर् लुक् भवति। अतो हे यथा भव इत्यत्र द्वादि गणे सर्वेषु धातुषु शपः अकारात् परस्य हेर् लुक् भवति। तथैव अत्रापि ज इत्यत्र यः अकारः तस्मात् परः यः हि तस्य हेः, अतो हेः इति सूत्रेण लुक् प्राप्तः, किन्तु स लुक् न भवति। कस्मात् कारणात् न भवति? असिद्धबदत्राभात् इति सूत्रं पठितम् अस्ति। किं भवति अनेन सूत्रेण? असिद्धबदत्राभात् इति सूत्रेण किं भवति? समानाश्रये आभीये कार्ये कर्तव्ये समानाश्रयम् आभीयं कार्यम् असिद्धं भवति, असिद्धवत् भवति। कृतम् अपि कार्यं यथा न कृतं तद्वद् भवति। अत्र इदं हन्तेर्जः इति सूत्रम् आभीयम् अस्ति। किं भवति आभीयम्? असिद्धबदत्राभात् इति सूत्रात् उपरि षष्ठाध्यायस्य चतुर्थे पादे पादान्तं यावत् भात् भादिकारम् अभिव्याप्य, भादिकारः पादान्तपर्यन्तं वर्तते। अतः षष्ठाध्यायस्य चतुर्थपादस्य समाप्तिपर्यन्तम् असिद्धबदत्राभात् इति सूत्रात् अग्रे यानि यानि सूत्राणि सन्ति तानि सर्वाणि आभीयानि सन्ति। तेषु आभीयेषु सूत्रेषु समानाश्रये कार्ये कर्तव्ये अन्यत् कृतं कार्यम् असिद्धं भवति। अत्र एकम् आभीयं कार्यमस्ति, हन्तेर्जः इति जादेशः, यत् कार्यं जातम्। अपरं कार्यमस्ति अतो हेः इति लुग्। इदमपि षष्ठस्य चतुर्थाध्यायस्य सूत्रं वर्तते आभीयम्। उभयम् अपि समानाश्रयं। कथं? हन्तेर्जः इत्यत्र किं निमित्तं? हिः। स हिः निमित्तं वर्तते तत्रापि स्थानीतया। अतो हेः इति सूत्रेपि हिः स्थानी वर्तते। हिः उभयत्रापि निमित्तम् अस्ति। अतः इदं द्वयम् अपि समाननिमित्तकं समानाश्रयम्। अतः समानाश्रये अतो हेः इति हेर् लुकि कर्तव्ये कृतं यत् समानाश्रयं हन्तेर्जः इति जादेशरूपं कार्यं तद् असिद्धं भवति। जादेशस्य असिद्धतया अतो हेः इति दृष्टौ सूत्रदृष्टौ अकारः नास्ति। यतोहि तस्य सूत्रस्य दृष्टौ ज आदेशः नास्ति, अपितु तस्य स्थानीयः हन् स एव वर्तते। अतः नकारात् परः हिः अस्ति, न तु अकारात् परः। तस्मात् कारणात् अतो हेः इति लुक् अत्र न प्रवर्तते इति उक्तमस्ति ग्रन्थे। किम्? आभीयतया जस्य असिद्धत्वात् हेर् न लुक्। हन्तेर्जः इति जादेशः आभीयः, अतो हेः इति लुक् अपि आभीयकार्यम्। अतः तस्मिन् आभीये कर्तव्ये अस्य जादेशस्य असिद्धत्वम् असिद्धबदत्राभात् इति सूत्रेण। जादेशस्य असिद्धत्वात् अकारात् परत्वाभावात् हेर् लुक् न भवति। अतः किं रूपं जायते? जहि। आशिषि तु हेः स्थाने
तुह्योस्तातङ्गाशिष्यन्यतरस्याम् इति तातङ्गादेशो भवति। स च जादेशं बाधित्वा जादेशात् प्रागेव भवति। हन् हि इत्यस्याम् अवस्थायां हन्तेर्जः इति जादेशः अपि प्राप्तः। तुह्योस्तातङ्गाशिष्यन्यतरस्याम् इति तातङ्गादेशोऽपि प्राप्तः। तत्र किं भविष्यति? परत्वात् जादेशं बाधित्वा तातङ्गादेश एव भवति आशिषि पक्षे। तातङ्गादेशे कृते किं रूपं जातं? हन् तात तातङ्गः ङित्वात् जलादित्वात् च हनः नकारस्य लोपो भवति, रूपं जायते हतात्। यथा प्रथम पुरुषैकवचने तथैव मध्यम पुरुषैकवचने अपि हतात् इति रूपं सिद्ध्यति। प्रथम पुरुषैकवचने हन्तु हतात्, मध्यम पुरुषैकवचने जहि हतात्। जहि इति प्रयोगः स्मर्यते ग्रन्थेषु। मया हतांस्त्वं जहि मां व्यथिष्ठा। पूर्णः श्लोकः अस्ति। कीदृशः पूर्णः श्लोकः कः अस्ति? द्रोणं च भीष्मं च जयद्रथं च कर्णं तथा अन्यानपि योधवीरान् मया हतांस्त्वं जहि मां व्यथिष्ठा। युध्यस्व जेतासि रणे सपत्नान्। तत्र जहि इति प्रयोगः वर्तते अयमेव। अग्रे द्विवचने थसः स्थाने तमादेशे नकारलोपे हतं, बहुवचने थस्य स्थाने तादेशे नकारलोपे हत इति रूपम्। उत्तम पुरुषे तु त्रिष्वपि वचनेषु आडागमो भवति। आडुत्तमस्य पिच्च स च पित् वर्तते। पित्वात् ङित् न भवति। अतः अजादौ अपि आव आम अनयोः प्रत्यययोः परयोः धातोः अकारस्य लोपो न भवति ङित्वा भावात्। आट् पित् अस्ति। आटः पित्वेन प्रत्ययः पित् संजातः। अपिच्च ङिन्न। यः पित् भवति सः ङित् न भवति। अपित् ङित् अस्ति। सार्वधातुकमपित् अपित् सार्वधातुकं ङिद्वत्। तेन रूपाणि भवन्ति मेः नि इति आदेशे हनानि हनाव हनाम। एवं च लोटि सर्वाणि रूपाणि जातानि। कानि कानि? हन्तु हतात्, हतां घ्नन्तु, जहि हतात्, हतं हत, हनानि हनाव हनाम। रूपं लिखितमस्ति जहि हनानि हनाव हनाम। अग्रे लङि लकारे लङि लकारे अपि लड्वत् प्रक्रिया भवति। हनधातोर्लङि अडागमे लङः स्थाने प्रथम पुरुषैकवचने तिवादेशे कर्तरि शप् इति शपि अधिप्रभृतिभ्यः शपः इति शपो लुकि। किं रूपं जातम्? अहन्ति। तेः इकारस्य इतश्च इति लोपे अहन्त। तकारस्य लोपः केन? तकारलोपः केन? वदन्तु। हल ङाभ्यो दीर्घात् सूतिस्य प्रिक्तं हल। हलन्तात् परः अहन् इति हलन्तं। तस्मात् परः ति इत्यस्य अप्रिक्तः तकारः तस्य लोपो भवति। तथैव मध्यम पुरुषैकवचने सेः अपि सकारस्य लोपो भवति। अतः उभयत्र एकं रूपं भवति। किम्? अहन्। टिपि अपि अहन्, सिपि अपि अहन्। टिपि तकारस्य लोपः, सिपि सकारस्य लोपः। हल ङाभ्यो दीर्घात् इति सूत्रेण। द्विवचने तसः तामि अहतां, बहुवचने अघ्नन् अन्ते इकारस्य लोपे
तकारस्य संयोगान्त लोपे। तत्र न हल्ङ्याभ्यो दीर्घात् इति सूत्रेण लोपो भवति। तस्य धातोः अकारस्य उपधायः भवति, अन्तेः तकारस्य लोपः हल्ङ्याभ्यो दीर्घात् इति न भवति। कस्मात् कारणात् न भवति? यतो हि सः तकारः अप्रिक्तः नास्ति, तेश्च नास्ति। हल्ङ्याभ्यो दीर्घात् इति सूत्रेण तेः अप्रिक्तस्य तकारस्य, सेः अप्रिक्तस्य सकारस्य, सोश्च अप्रिक्तस्य सकारस्य लोपो भवति। अत्र तु अन्तेः तकारः अस्ति, तत्र अकारः अपि वर्तते, अन्त नकारः अपि वर्तते, अकारः अपि वर्तते, अन्त इति प्रत्ययः अस्ति। सः अप्रिक्तसंज्ञकः नास्ति। अप्रिक्तत्वाभावात् तेश्च अवयवत्वाभावात् लोपो न भवति हल्ङ्याभ्यो दीर्घात् इति सूत्रेण। तर्हि केन? संयोगान्तस्य लोपः इति सूत्रेण। संयोगान्तं यत् पदं, किं पदम् अस्ति संयोगान्तम्? अहन्त, तदन्तस्य तकारस्य लोपो भवति। किं रूपं जातम्? अहन्, अघ्नन्। अहं तु प्रथमपुरुषैकवचने भवति। अत्र तु हन्तौ परे हन् धातोः अकारस्य उपधायाः लोपो भवति गमहन् जन् इति सूत्रेण। नकारे परे हकारस्य कुत्वेन घकारो भवति। तर्हि रूपं सिद्धम् अघ्नन्। एवं च प्रथमपुरुषे त्रिषु वचनेषु अहन्, अहताम्, अघ्नन्। मध्यमपुरुषे मध्यमपुरुषैकवचने अहन्, द्विवचने ठसः तमि, अहतं, बहुवचने ठस्य तादेशे अहत। उत्तमपुरुषैकवचने मिपः अमादेशे सम्मेलने अहनम्। द्विवचने बहुवचने च सकारलोपे अहन्व, अहन्मा। एवं च लङि-लकारे सर्वाणि रूपाणि जातानि अहन्, अहताम्, अघ्नन्। अहन्, अहतम्, अहत, अहनम्, अहन्व, अहन्मा। विधिलिङि कश्चित् विशेषो नास्ति। हन धातोः लङि, लङः तिपि, शपि, शपः, लुकि, यासु ढागमे, यासुटः सकारस्य लिङः सलोपो नन्त्यस्य इति लोपे, तेः इकार लोपे किं जातं रूपं? हन्यात्। एवमेव सकारस्य सर्वत्र लोपो भविष्यति यासुटः सकारस्य। अतः परत्वाभावात् यासुटः इयादेशो न भवति, या एव अवशिष्यते। तर्हि कानि रूपाणि भवन्ति? हन्यात्, हन्यातां, हन्युः, हन्याः, हन्यातं, हन्यात, हन्यां, हन्याव, हन्यामा। विधिलिङ्गः रूपम् अत्र ग्रन्थे न दत्तम् अस्ति सुग्राह्यत्वात्। अग्रे आशीर्लिङि रूपाणि वक्तव्यानि। आशीर्लिङि विशेषः अस्ति। स कः? तत्र हनः स्थाने बधादेशो भवति। केन सूत्रेण भवति? हनो वध लिङि इति सूत्रेण। तस्मात् सूत्रात् प्राक् सूत्रम् उपन्यस्यते आर्धधातुके। इदम् अधिकारसूत्रं वर्तते। अग्रिमेषु सूत्रेषु अनुवृत्तं भवति इदं सूत्रम्, अधिकारोऽयं वर्तते। अतः लिखितम् आर्धधातुके इत्यधिकृत्य अस्य सूत्रस्य अधिकारं विधाय अग्रिमाणि सूत्राणि सन्ति। अग्रे सूत्रमस्ति हनो वध लिङि, लुङि च इति सूत्रद्वयं सहैव उपन्यस्यते। अनयोः सूत्रयोः अर्थः स्पष्टः अस्ति सूत्रे एव। अतः वृत्तिः न लिखिता। अनुवृत्तेः काचन आवश्यकता अत्र नास्ति, अनुवृत्तिर्नास्त्येव। हनो वध लिङि, हनः इति
षष्ठ्येकवचनान्तं बध इति प्रथमैकवचनान्तं सापि प्रथमा लुप्ता वर्तते, लुप्तविभक्तिकस्य निर्देशो वर्तते। लिङि इति सप्तम्येकवचनान्तं, लिङ् इति निमित्तं, हन् इति स्थानी, वध इति आदेशः, सर्वमस्ति। अर्थो जातः हन्तेः धातोः स्थाने बध इति अदन्तः आदेशो भवति लिङि लकारे। अत्र परसप्तमी नास्ति, वक्ष्यति ग्रन्थकारः। आर्धातुके इत्यत्र या सप्तमी सा विषयसप्तमी वर्तते। अतः अर्थो भवति आर्धातुक लिङ् विषये। तेन किं भवति? लिङः उत्पत्तेः प्रागेव यदा आर्धातुक लिङ् आशीर्लिङ् विवक्षितो भवति तदा लकारोत्पत्तेः प्रागेव हनः स्थाने वधादेशो भवति। तेन किं भविष्यति? अतो लोपः इति अकार लोपो भविष्यति लुङि लकारे। अत्रापि आशीर्लिङि अपि, परन्तु तत्र अकारलोपस्य फलं वक्ष्यति उपधावृद्धेः अभावः। बध इति आदेशः अकारान्तः अस्ति। बध इत्यत्र यः अकारः अन्त्यः स उच्चारणार्थः मुखसुखार्थः नास्ति, अपितु आदेशस्य अवयवः अस्ति। तस्य अकारस्य अतो लोपः इत्यनेन लोपो भवति। कदा भवति? यदा लिङः उत्पत्तिः, लुङः वा उत्पत्तिः प्राक् न भवति, अपितु प्रथमं आशीर् लिङ् विवक्षायाम् अथवा लुङ् लकार विवक्षायां हनो बध लिङि इति सूत्रेण लुङि च इति सूत्रेण हनः स्थाने बधादेशः प्रथमं भवति। तदा किं भवति? अनन्तरं लिङि लकारे अथवा लुङि लकारे आगते लकारस्य स्थाने तिवाद्यादेशे कृते किं भवति? बधादेशस्य अन्त्यस्य अकारस्य अतो लोपः इति सूत्रेण लोपो भवति। अतो लोपः इत्यस्य अर्थः कः? आर्धधातुकोपदेशकाले यद् अदन्तं तस्य अदन्तस्य अकारस्य लोपो भवति आर्धधातुके प्रत्यये परे। तो आर्धधातुकः कः अस्ति? आशीर्लिङ् लुङ् च। तस्य उपदेशकाले अदन्तः कः? बध इति। कदा? यदा लकारोत्पत्तेः प्रागेव बधादेशो भवति तदा। प्रागेव कथं भवति? तो विषय सप्तमी स्वीकारात्। आर्धधातुक विषये अर्थात आर्धधातुक विवक्षायाम् अनोबध लिङि, आर्धधातुके लिङि अर्थात आर्धधातुक लिङ् विवक्षायां लिङ्गुत्पत्तेः प्रागेव बधादेशः। अवगतः अर्थः? बधादेशः अदन्तः अस्ति इति स्मरणीयं। किंच अयं बधादेशः लकारोत्पत्तेः प्रागेव भवति। तो हन धातोः आशीर्लिङ् विवक्षायां हनुबध लिङि इत्यनेन बधादेशे बध धातोः लिङ् लकारः आगच्छति। लिङि लकारे लकारस्थाने तिवादेशे अत्र आर्धधातुक संज्ञा वर्तते आशीर्लिङ्गः लिङ्गाशीषि इति सूत्रेण। तेन शप न भवति, आर्धधातुके शप विकरणो न भवति। अतः तस्य लुगागमोपि लुगादेशोपि न भवति। तर्हि या सुटः सकारस्य अत्र लोपोपि लिङः सलोपो नन्त्यस्य इति सूत्रेण न भवति। सार्वधातुक लिङः एव सकारस्य लोपो भवति। अत्र यत्र संयोगादिः सकारः भवति तिपि प्रत्यये शिपि प्रत्यये च इकारस्य लोपे कृते बध बध यास त बध यास स त स त इति संयोगः स स इति संयोगः। तस्य संयोगादेः सकारस्य स्को संयोगाद्योरन्ते च इत्यनेन लोपो भवति। बध अकारस्य
अतो लोपः इति सूत्रेण लोपो भवति। आर्धातुकोपदेश काले यत् अदन्तम्, आर्धातुकोपदेशः कः? लिङ् लुङ्, तस्मिन् काले यः अदन्तः बध इति तस्य अकारस्य आर्धातुके प्रत्यये परे याति इति प्रत्यये यासि इति प्रत्यये परे लोपो भवति। अकार लोपे कृते किं रूपं जातं? बध या त, सकारस्य तु लोपः कृतः। यत्र संयोगादि सकारः अन्ते नास्ति तत्र लोपो न भवति। अन्येषु प्रत्ययेषु द्विवचनादिषु लोपो न भवति, तत्र सकारः श्रूयते। तेन आशीर्लिङ्गी रूपाणि भवन्ति वध्यात् वध्यास्तां वध्यासुः, वध्याः वध्यास्तं वध्यास्त, वध्यासं वध्यास्व वध्यास्म। प्रथम पुरुषैक वचने मध्यम पुरुषैक वचने तेः इकारस्य सेः इकारस्य लोपे कृते सत इति संयोगो भवति, स इति संयोगो भवति, तस्य संयोगस्य आदेः सकारस्य स्कोः इति लोपो भवति। तेन आशीर्लिङ्गि रूपाणि उक्तानि। अत्र रूपाणि उक्तानि सन्ति। अनुबधलिङ्गि लुङि च बधादेशो दन्तः आर्धातुके इति विषयसप्तमी। तेन आर्धातुकोपदेशकारे अकारान्तत्वात् कस्य? बधादेशस्य। अतो लोपः इति लोपः रूपाणि वध्यात् वध्यास्ताम् इत्यादीनि। आर्धातुके किम्? आर्धातुके इत्यधिकारे सूत्रं वर्तते हनोबधलिङ्गि इति। तेन आर्धातुके लिङ्गि अर्थात् आशीर्लिङ्गि एव बधादेशो भवति। यदि आर्धातुके इति नोच्येत तर्हि अनुबधलिङ्गि इत्यनेन सार्वधातुके लिङ्गि अर्थात् विधिलिङ्गि अपि बधादेशः प्रसज्येत। तत्र मा भूत्, तदर्थम् आर्धातुके इति उक्तं वर्तते। तेन विध्यादौ हन्यात्, विधिलकारे हन्यात् हन्यातां हन्युः रूपाणि उक्तानि एव, एतानि एव रूपाणि भवन्ति, तत्र बधादेशो न भवति। हन्तेरिति णत्वं प्रहण्यात्, हन्यात् इत्यत्र विधिलिङ्गि प्र इति उपसर्गयोगे प्रहन्यात् इत्यत्र धातोः नकारस्य णत्वं भवति। केन सूत्रेण? हन्तेरत् पूर्वस्य। तत्र योग विभागः कृतः वर्तते, तस्य फलम् अति तत्र निर्दिष्टं। हन्तेः इति एकः योगः, अत्पूर्वस्य इति अपरः योगः। हन्तेः इति योगेन प्रहण्यात् इत्यत्र प्र इति उपसर्गस्थात् निमित्तात् रेफात् परस्य हन् धातोः नकारस्य अणत्वं भवति। प्रहण्यात् प्रहण्यातां प्रहण्युः इत्येवं प्रकारेण रूपाणि भवन्ति। अन्ते इति णत्वं प्रहण्यात्। अग्रे अवधीत इति रूपं लुङि लकारे साधनीयम् अस्ति। समयः किं साधयितुं शक्यते? लुङि लकारे विवक्षिते अत्रापि लकारोत्पत्तेः प्रागेव लुङि च इति सूत्रेण हन् धातोः स्थाने बधादेशः कर्तव्यः। बध इति धातोः लुङ् लकारः आगच्छति, अडागमो भवति। अवध ल लुङः लकारः ल अवशिष्यते। लकारस्य स्थाने प्रथम पुरुषैक वचने तिवादेशे अबध ति चिले लुङि इति चिलौ, चिलेः स्थाने चिलेः सिच् इति सिच् भवति। अबध स ति सिचः इडागमो भवति। हन् धातुः अनिट् वर्तते। वध अयम् अनिट् नास्ति, अयं तु अनेकाच वर्तते। वध अयं सेट् वर्तते, अतः सिचः इडागमो भवति। अत्र एकाचो उपदेशे नुदात्तात् इति निषेधो न प्रवर्तते। वध इत्यस्य धातोः अनेकाच्त्वात् सिचः इडागमे किं रूपं जातम्? अबध इ स ति। तेः इकारलोपे तकारस्य अप्रिक्त संज्ञायां तस्य अस्ति सिचो प्रिक्ते इति ईडागमो भवति। अबध इ स ईत। बध धातोः अकारस्य अतो लोपः इति लोपो भवति। अबध इ स ईत। सकारस्य इट इति लोपे इडागमस्य सकार इकारस्य
ईडागमस्य च ईकारस्य द्वयोः स्थाने सवर्णदीर्घो भवति। किं रूपं जातम्? अवधीत। अत्र अल्लोपस्य स्थानिवद् भावेन किं भवति? वृद्धिर्न भवति। यदि अयम् आदेशः अदन्तो न भवेत् अपितु धकारान्तः स्यात्, यदि बध इत्यत्र अकारस्य उच्चारणार्थत्वं स्वीक्रियेत तर्हि बधधातोः अदन्तत्वे बधधातोः उपधायाः अकारस्य अतो हलादिर्लघोः इति सूत्रेण विकल्पेन वृद्धिप्रसङ्गः स्यात्। सा वृद्धिः मा भूत्, अतएव बध अयम् आदेशः अदन्तः स्वीकृतः। अदन्तत्वे स्वीकृते अतो लोपः इति अकारलोपे तस्य अल्लोपस्य अचः परस्मिन् पूर्वविधौ इति सूत्रेण स्थानिवद् भावे अकारस्य वृद्धिः न भवति इति उक्तम्। अल्लोपस्य स्थानिवत्वात् अतो हलादेः इति न वृद्धिः, अन्यथा अवाधीत अवधीत इति रूपद्वयं स्यात्। अदन्ते आदेशे स्वीकृते अकारस्य लोपे तस्य स्थानिवद् भावेन वृद्ध्यभावे एकमेव रूपं भवति अवधीत। तेन लुङ् लकारे अवधीत अवधिष्ठाम् अवधिषुः अवधीः अवधिष्ठम् अवधिष्ठ अवधिषम् अवधिष्व अवधिष्म इति रूपाणि जातानि। लृङ् लकारेपि लिट् लकारवत् स्यस्य इडागमो भवति, अतः रूपाणि भवन्ति अहनिष्यत् अहनिष्यताम् अहनिष्यन् अहनिष्यः अहनिष्यतम् अहनिष्यत अहनिष्यम् अहनिष्याव अहनिष्यामः। एवं च सर्वेषु लकारेषु अस्य धातोः रूपाणि प्रदर्शितानि। अत्रैव भवतु पाठविरामः। ओम शान्तिः शान्तिः शान्तिः।